ଜୟ ଶ୍ରୀରାମ, ଜୟ ତ୍ରିବିକ୍ରମାୟ ନମଃ। ଆମ ଝରଣମାଳା ଆଶ୍ରମ, ବାବା ମୈତ୍ରୀ ବ୍ରହ୍ମଚାରୀଙ୍କର ଆଶ୍ରମରେ ଏକ ନ୍ୟୁଜ୍ ଚ୍ୟାନେଲ୍ ଗୋଟେ ଖୋଲା ହେଇଛି। ସେଇ ଚ୍ୟାନେଲରେ କେମିତି ଠାକୁରଙ୍କର ପୂଜା ହେଉଛି, କେମିତି ନୀତିକାନ୍ତି ଆମର ହେଉଛି, ସବୁ ଶନିବାର, ମଙ୍ଗଳବାର ଆପଣଙ୍କୁ ଅପଡ଼େଟ୍ ମିଳିଯିବ। ଆଉ ଆମ ସହ ଯୋଡ଼ିବା ପାଇଁ ଆପଣ ଚ୍ୟାନେଲଟାକୁ ସବସ୍କ୍ରାଇବ୍ କରନ୍ତୁ। ଆଉ ଯଦି କିଛି ଗୋଟେ ଆମର ତରଫରୁ କିଛି ଭୁଲ ହେଲା, ସେଇଟା ଆପଣ କ୍ଷମା କରିବେ। ଜୟ ସୀତାରାମ। ରାମ ରାମଚନ୍ଦ୍ର ପାଦं ପୂଜୟାମି। ॐ श्रीमातसीतादेव पादं पूजयामि। ॐ श्रीराम लक्ष्मण पादं पूजयामि। ॐ श्रीचन्द्राय पादं पूजयामि। ॐ मारुतिनन्दन पादं पूजयामि। नमस्करोमि। ॐ जय श्रीराम। ॐ ॐ त्रिविक्रमाय नमः। आद्य कज्जल ग्रहित चक्षुभ्यः कज्जलरम्य सौभाग्यं शान्तिकारकं कार्पणचतुरपतनं ग्रहणं परमेश्वरः। ॐ भूर्भुवस्य भगवते सीताराम संयुक्त नेत्राभ्यं कज्जल समर्पयामि। ॐ ॐ त्रिविक्रमाय नमः। नेत्राभ्यं कज्जल समर्पयामि। नमस्करोमि। ॐ हं हनुमते, ॐ हुं हनुमते, ॐ हुं हनुमते महात्रिपुर, ॐ हुं हनुमते, ॐ हुं हनुमते, ॐ हुं हनुमते नमः। ॐ बाबा महावीर हनुमन्त सङ्कटमोचन त्रिविक्रमाय नमः। ଚୈତ୍ର ମାସ ମଙ୍ଗଳବାରରେ ବ୍ରହ୍ମ ମୁହୂର୍ତ୍ତରେ ବାବା ମହାରୁଦ୍ର ତ୍ରିବିକ୍ରମାୟଙ୍କ ଚରଣରବିନ୍ଦେ ଅକ୍ଷତଂ ସମର୍ପୟାମି। ନମସ୍କରୋମି। ॐ ହं ତ୍ରିବିକ୍ରମାୟ ନମଃ। ପାଦ୍ୟं ପୂଜୟାମି। ॐ हुं त्रिविक्रम नमः। पाद्यं पूजयामि। ॐ हुं त्रिविक्रम नमः। पाद्यं पूजयामि। ॐ हुं त्रिविक्रम नमः। पाद्यं पूजयामि। नमस्करोमि। ॐ रामचन्द्राय नमः। ॐ पूजयामि। नमस्करोमि। ॐ अघ्नाय नमः। काटिं पूजयामि। नमस्करोमि। ॐ लङ्कदहन नमः। पाशं पूजयामि। नमस्करोमि। ॐ राममणिप्रद नमः। नाभिं पूजयामि। नमस्करोमि। ॐ सागरलङ्घन नमः। मध्यं पूजयामि। नमस्करोमि। ॐ लङ्कवरदाय नमः। केशवलि पूजयामि। नमस्करोमि। ॐ सन्धिमणिहत नमः। स्थानं पूजयामि। नमस्करोमि। ॐ सौमित्रिप्रणदय नमः। वक्षस्थलं पूजयामि। नमस्करोमि। ॐ कण्ठितदशवदनं कण्ठ पूजयामि। नमस्करोमि। ॐ रामभीषकर्ण नमः। हस्त पूजयामि। नमस्करोमि। ॐ मन्त्ररचितरामायणं नमः। वक्त्रं पूजयामि। नमस्करोमि। ॐ प्रश्नवदनाय नमः। वदनकुलं पूजयामि। नमस्करोमि। ॐ पिङ्गलनेत्राय नमः। नेत्रं पूजयामि। नमस्करोमि। ॐ श्रोतिपरगाय नमः। श्रोति पूजयामि। नमस्करोमि। ॐ ऊर्ध्वपण्डधरण नमः। ललाटं पूजयामि। नमस्करोमि। चतुर्थावनश्चरं पञ्चमामरणे ओमयवताय गजरदाय नमः। ॐ पण्डरेण गजरदाय नमः। ॐ वाहन गजरदाय नमः। ॐ कोमुद गजरदाय नमः। ॐ अञ्जन गजरदाय नमः। ॐ पुष्पदन्त गजरदाय नमः। ॐ सर्वाभीम गजरदाय नमः। ॐ सुप्रीतिका गजरदाय नमः। ॐ हरिसिद्धवने पीठ दिखाय जो पिचास उलट बोल कुदे आवाज जंत्र उलट दे भ्राज समान उलट कर दे दुष्ट विधान शब्द साचा पिंड काचा फोरो मंत्र ईश्वर वाच। ओम ज्वार हनुमंत एकदश वक्रताय रुद्र तत्र चंद्र सदगदाय चंद्र सदगाय मंत्र सदगाय भूतनाथ गदगाय सर्व शत्रु विनाशकाय स्वाहा। ओम हं हनुमते रुद्रात्मकाय हुं फट् स्वाहा। ओम हनुमंत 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 रुद्रात्मकाय हुं फट् स्वाहा। हुं हनुमंत रुद्रात्मकाय हुं फट् स्वाहा। हुं हनुमंत रुद्रात्मकाय हुं फट् स्वाहा। ॐ बलभद्र जगन्नाथ सुभद्राचं सुदर्शन ब्रह्म स्वरूपाय चतुर्धाम नमः। ॐ दाखिल लक्ष्मणस्य वाम च जनाकात प्रेत भारते शतवन्दे रघुनन्दनं सर्वरूपमय देवी सर्वदेवतम् आदुहि सर्वं तां नमामि परमेश्वरः। समग्र संसार मानव दानव समस्त शक्तिराजिना जगदि सुखद गदर निर्धन रूप वरदाता ग्रह रोगी जनार्दनम्। ॐ रवि महाग्राय नमः। ॐ रवि महाग्राय नमः। ॐ रवि महाग्राय त्र्यम्बकं तथाधिदेवता अग्नि इष्टदेवनस्य इष्टदेवी मातङ्गे। ॐ ह्रीं क्लीं श्रीं माधूं। ह्रीं क्लीं हुं आग्निभरा धर्मपत्नी छाय संध्या सज्ञा अग्निकपेल चण्डदवदा तदस्त्र ॐ रवि महाग्रस्य प्रियाय नमः ॐ चन्द्रमहाग्राय नमः धर्मपत्नी रोहिणी आदिदेवता उमादेवी प्रदादिदेवता जल इष्टदेव श्रीराम इष्टदेवा भुवनेश्वरी ॐ ह्रीं भुवनेश्वर्य नमः अग्निपिङ्गल चण्डदेवता मृग ॐ चन्द्रमहाग्रस्य प्रियाय नमः ॐ मङ्गलमहाग्राय नमः धर्मपत्नी निर्वासी आदिदेवता कार्तिकेय प्रदादिदेवता पृथिवी इष्टदेव परशुराम इष्टदेव बगलामुखी ॐ ह्रीं बगलामुखी सर्वद्रष्टानं वाचं मुख्यं पद्यं स्तम्भचिः कीलक्रोधि विनाशनं स्वाहा अग्निद्रव चण्डदेवता भङ्गे ॐ मङ्गलमहाग्रस्य परिवराय नमः ॐ बुधमहाग्राय नमः धर्मपत्नी सुमाली देवी आदिदेवता महाविष्णु प्रदादिदेवता नारायण इष्टदेव वामन इष्टदेव महाचन्द्र सुन्दरी ॐ ह्रीं काळ ह्रीं हाशकळा ह्रीं हासाकळा ह्रीं स्वाहा अग्निजाठरा चण्डदेवता वीचिकसरा ॐ बुधमहाग्रसम्राय नमः ॐ बृहस्पति महाग्राय नमः धर्मपत्नी तारा अधिदेवता ब्रह्मा राधिदेवता इन्द्र इष्टदेव श्रीबलभद्र इष्टदैवाग्रतारा ॐ नमस्तारय महताराय सकलस्ताराय तार ताराय तार तार ह्रीं स्वाहा अग्नेशे चण्डदेवता पदाग्रा ॐ बृहस्पति महाग्रसम्राय नमः ॐ शुक्र महाग्राय नमः धर्मपत्नी मेनका अधिदेवता इन्द्र तथाधिदेवता इन्द्राणि इष्टदेव वराह इष्टदेव महालक्ष्मी ॐ ऐं ह्रीं श्रीं क्लीं नाम भगवते महेश्वरन्नपन्य स्वाहा ॐ श्रीं ह्रीं श्रीं कामल कमलालये श्रीं ह्रीं श्रीं महालक्ष्मी नमः अग्निहाटक चण्डदेवता सोदे ॐ शुक्रमहाग्रसमयूराय नमः ॐ शनिश्चरमहाग्राय नमः धर्मपत्नी चित्रवते आदिदेवता जमराज राजदेवता प्रजापते इष्टदेव कल्किनारायण जगन्नाथ इष्टदेवा दक्षिणकाली ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं दाक्षिणकालिके क्रीं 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 हुं हुं रामचन्द्राय नमः ॐ राम रामचन्द्राय नमः पुष्पं पादे समर्पयामि ॐ राम रामचन्द्राय नमः हस्ते पुष्पं समर्पयामि ॐ राम रामचन्द्राय नमः मस्तके पुष्पं समर्पयामि ॐ राम रामचन्द्राय नमः मस्तके तुलसीदण्ड समर्पयामि ॐ राम रामचन्द्राय नमः ॐ श्रीमाता सीतादेवी पुष्पं पादे समर्पयामि ॐ श्रीमाता सीतादेवी पुष्पं पादे समर्पयामि ॐ श्रीलं लक्ष्मणाय नमः ॐ श्रीमाता सीतादेवी नमः हस्तपुष्पं समर्पयामि ॐ श्रीमाता सीतादेवी नमः मस्तकपुष्पं समर्पयामि ॐ श्रीलं लक्ष्मणाय नमः पुष्पं पादे समर्पयामि ॐ श्रीलं लक्ष्मणाय नमः मस्तकपुष्पं समर्पयामि ॐ श्रीलं लक्ष्मणाय नमः ॐ राम रामचन्द्राय नमः राम रामचन्द्राय नमः ॐ राम रामचन्द्राय नमः गळारे पुष्पहार समर्पयामि नमस्करोमि ॐ राम रामचन्द्राय नमः गळारे पुष्पहार समर्पयामि नमस्करोमि ॐ राम रामचन्द्राय नमः गळारे पुष्पहार समर्पयामि नमस्करोमि ॐ राम रामचन्द्राय नमः ॐ राम रामचन्द्राय नमः ॐ ॐ श्रीचन्द्राय नमः पुष्पं पादे समर्पयामि नमस्करोमि ॐ श्रीचन्द्राय नमः पुष्पं पादे समर्पयामि नमस्करोमि ॐ ॐ ॐ मन्दिराय वर्भसंहताय मारुतिमन्दराय गृहणाभ्यं पुष्पं मन्त्राहिनं क्रियाहिन भक्तिनं त्रिशाकरणपत्रपुष्पं पाद समर्पयामि बाबा मारुतिनन्दनाय नमः ॐ मन्दिराय वर्भसंहताय मारुतिमन्दराय गृहणाभ्यं पुष्पं मन्त्राहिन क्रियाहिन भक्तिनं त्रिशाकरणपत्रपुष्पं पाद समर्पयामि ॐ मारुतिनन्दनाय नमः ॐ मारुतिनन्दनाय नमः नमस्ते पुष्पं समर्पयामि ॐ मारुतिनन्दनाय नमः मस्तके तुलसीदण्ड समर्पयामि ॐ मारुतिनन्दनाय नमः ॐ मारुतिनन्दनाय नमः ॐ मारुतिनन्दनाय नमः मस्तके तुलसीदण्ड पुष्पं समर्पयामि नमस्करोमि महारुद्र त्रिविक्रमाय नमः। ଚୈତ୍ର ମାସ ମଙ୍ଗଳବାରରେ ବାବା ମହାରୁଦ୍ର ତ୍ରିବିକ୍ରମ ଚରଣେ। ଓಂ ହୋಂ ତ୍ରିବିକ୍ରମାୟ ନମଃ। ఓం అంజనాయ గర్భసమ్మతాయ మారుతిమంత్రంజనాయ గ్రహణాజ్యం పుష్పం మంత్రాయ హిరంగ్రియాయ భక్తినం విశాఖపత్ర పుష్పం పాదే సమర్ప్యామి బాబా మహారుద్ర త్రివిక్రమాయ నమః। ఓం అంజనాయ గర్భసమ్మతాయ మారుతిమంత్రంజనాయ గ్రహణాజ్యం పుష్పం మంత్రాయ హిరంగ్రియాయ భక్తిహం విశాఖపత్ర పుష్పం పాదే సమర్ప్యామి బాబా మహారుద్ర త్రివిక్రమాయ నమః। ఓం హం త్రివిక్రమాయ నమః పాదపుష్పం సమర్ప్యామి। ఓం హం త్రివిక్రమాయ నమః పాదపుష్పం సమర్ప్యామి। ఓం హం త్రివిక్రమాయ నమః పాదపుష్పం సమర్ప్యామి। హనుమరంజన్ శోధవాయ పుత్ర మహాబల రామేష్ట భగవన్ సదా వెంగాఖ్యం నమిత విక్రమ్ ఉదరిగమనం సీతాసుఖ వినాశన లక్ష్మణ దాసగవ మహారుద్ర త్రివిక్రమ పాదపుష్పం సమర్ప్యామి నమస్కరోమి బాబా మహారుద్ర త్రివిక్రమాయ నమః। హే బాబా మహారుద్ర త్రివిక్రమాయ నమః। ఓం బాబా మహారుద్ర త్రివిక్రమాయ నమః। హే బాబా పవన సోత హనుమంతాయ నమః। ఓం హం త్రివిక్రమాయ నమః। బాబా మహారుద్ర త్రివిక్రమాయ నమః। చైత్రమాస మంగళవారరే బ్రహ్మ ముహూర్తరే బాబా మహారుద్ర త్రివిక్రమ చరణారే పుష్పహార సమర్ప్యామి నమస్కరోమి బాబా మహారుద్ర త్రివిక్రమాయ నమః। గళారే పుష్పహార సమర్ప్యామి। ఓం ఓం బాబా మహారుద్ర త్రివిక్రమాయ నమః। గళారే పుష్పహార సమర్ప్యామి నమస్కరోమి బాబా మహారుద్ర త్రివిక్రమాయ నమః। గళారే పుష్పహార సమర్ప్యామి। ఓం హోం త్రివిక్రమాయ నమః। బాబా మహారుద్ర త్రివిక్రమాయ నమః। హస్తపుష్పం సమర్ప్యామి నమస్కరోమి। ఓం హనుమాన్ అంజలి చోదా వాయు పుత్ర మహాబల రామిష్ట భరణ సభ వెంగాఖ్యం అమిత విక్రమ్ ఉదాధికమేణం సదాశుక వినాశన లక్ష్మణ ప్రదాత దాస గ్రీతపద బాబా మహారుద్ర త్రివిక్రమాయ నమః। ఓం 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 విక్రాయ నమః। నాసా ప్రదేశం లోకం దదస్యామి। ఓం త్రిపుర సుందర్యాయ నమః। ఓం హ్రీం క్లీం చాముండాయ విచే। ఓం మహాత్రిపుర సుందర్య నమః। ఓం హ్రీం కాళహర్మకం సాకార స్వాహ। ఓం మహాత్రిపుర సుందర్య నమః। నాసా ప్రదేశం నమస్యామి। ఓం సాగర్యాయ నమః। ఓం బ్రహ్మచర్యాయ నమః। ఓం చంద్రహండర్యాయ నమః। ఓం కస్మండర్యాయ నమః। ఓం స్కందవర్యాయ నమః। ఓం కాసర్యాయ నమః। ఓం కాళర్యాయ నమః। ఓం మహావర్యాయ నమః। ఓం కేజర్యాయ నమః। ఓం మహాత్రిపుర సుందర్యాయ నమః। ధూపం దదస్యామి నమస్కురిమానో। ఓం సర్వదేవదేవతానం నాసా ప్రదేశం ధూపం దదస్యామి నమోమాయ నమః। నవేదం గృహణాయ భుజనాయ। ఓం హం త్రిక్రాయ నమః। ఓం హం త్రివిక్రమాయ నమః। నవేదం గ్రహణాయ భోజనాయ బాబా మహారుద్ర త్రివిక్రమాయ నమః। హే బాబా మహారుద్ర త్రివిక్రమాయ నమః। నవేదం గ్రహణాయ భోజనాయ। ఓం హోం ఓం హోం ఓం హోం త్రివిక్రమాయ నమః। నవేదం గ్రహణాయ భోజనాయ। ఓం హోం త్రివిక్రమాయ నమః। ఓం హోం త్రివిక్రమాయ నమః। ఓం హోం త్రివిక్రమాయ నమః। ఓం హోం త్రివిక్రమాయ నమః। హే బాబా మహారుద్ర త్రివిక్రమాయ నమః। నవేదం గ్రహణాయ భోజనాయ। ఓం హోం త్రివిక్రమాయ నమః। ఓం హోం త్రివిక్రమాయ నమః। ఓం హోం త్రివిక్రమాయ నమః నమః। నవేదం గ్రహణాయ భోజనాయ। ఓం హోం త్రివిక్రమాయ నమః। నవేదం గ్రహణాయ భోజనాయ। ఓం త్రివిక్రమాయ నమః। నవేదం గ్రహణాయ భోజనాయ। ఓం హం త్రివిక్రమాయ నమః। ఆచమనాయ। ఓం హం త్రివిక్రమాయ నమః। ఆచమనాయ। ఓం హం త్రివిక్రమాయ నమః। ఆచమనాయ। ఓం హం త్రివిక్రమాయ నమః। ఓం త్రివిక్రమాయ నమః। ప్రాణేశ్వాహ సమనాయ స్వాహ। ఓం హం త్రివిక్రమాయ నమః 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 నమః। ఓం హం త్రివిక్రమాయ నమః నమః। ఓం హం త్రివిక్రమాయ నమః నమః నమః। ఓం హం త్రివిక్రమాయ నమః నమః నమః। ఓం హం త్రివిక్రమాయ నమః నమః నమః। ఓం హం త్రివిక్రమాయ ఆచమన సమర్ప్యామి। ఓం ఐం హ్రీం క్లీం చాముండాయ విచే మహాత్రిపుర నమః। ప్రాణేశ్వరి సోనాయ స్వాహ। ओम चंदनवेदं ग्रहणाय रस्यामि। ओम चंदनवेदं ग्रहणाय चंदनवज्र चंदन प्राणि जपने सुनाय स्वाहा। ओम वनस्पति रासदेव श्रुवतिवरं धोपं समर्पयामि नमस्करोमि। ओम वनस्पति रासदेव श्रुवतिवरं धोपं समर्पयामि नमस्करोमि। ओम वनस्पति रासदेव श्रुवतिवरं धोपं समर्पयामि नमस्करोमि। ओम धोपन्दे आचमनाय समर्प्यामि। सदन्तो सस्ते सस्ते मतिमातिव शोभं ददासि। दारिद्र्य दोष भयहारिणि कत्वादन्य सर्वोपकार करणाय सादार्थ सीता सर्वमंगल मंगल्ये शिवे सर्वार्थ साधिके शरणं त्र्यंबिके गौरी नारायणी नमस्तोते। शरणागत दिनार्थान परित्राण परायणे सर्वस्वातिहारे देवी नारायणी नमस्तोते। सर्वे स्वरूपे सर्वेशे सम्यनित्ये भय भ्यत्राय नो देवी दुर्गे देवी नमस्तोते। रोगनसासा पहसे रष्टातो सकलराभीष्टानं त्वामाश्रितानं न विपरणं त्वामाश्रिताः सन्ति प्रयन्ति सर्वबाधात्यल्लक्य साकीरेश्वरि। एवमेव त्रिया कार्यमस्मद्वैरिविनाशनम्। एते श्री सप्तशक्ति संवर। ओम सायकदुर्गाय नमः, ओम रामचन्द्रदुर्गाय नमः, ओम चन्द्रघण्टदुर्गाय नमः, ओम कुष्माण्डदुर्गाय नमः, ओम स्कन्दमादुर्गाय नमः, ओम कातोलिदुर्गाय नमः, ओम कालदुर्गाय नमः, महागणदुर्गाय नमः, सिद्धिदातृदुर्गाय नमः, ओम त्रिपुरसुन्दरिर्गाय नमः, ओम त्रिपुरसुन्दरिर्गाय नमः, ओम दशभुज त्रिपुरसुन्दरिर्गाय नमः। ଭକ୍ତି ପୁଷ୍ପାଞ୍ଜଳି ସମର୍ପୟାମି ନମସ୍କରୋମି। ମାଲୋ, ଭକ୍ତମାନଙ୍କର ମନୋବାଞ୍ଛା ପୂର୍ଣ୍ଣ କରି, ଭକ୍ତମାନଙ୍କୁ ବିପଦ ଓଡ଼ିଶାବାସୀର ମନୋବାଞ୍ଛା ପୂର୍ଣ୍ଣ କରି ଭକ୍ତି ପୁଷ୍ପାଞ୍ଜଳି ସମର୍ପୟାମି। ଓମ୍ ସର୍ବଦେବ ଦେବତାରಂ ଭକ୍ତି ପୁଷ୍ପାଞ୍ଜଳି ସମର୍ପୟାମି। ବର୍ତ୍ତମାନ ଭଗବାନଙ୍କୁ ଆମେ ଦେଖେଇବା ସେ ଆମେ କେମିତି ସକାଳୁ ତାଙ୍କର ପାଦ ସେବା କରି ଚନ୍ଦନ ସିନ୍ଦୁର ପୁଷ୍ପ ଧୂପ ଦୀପ ନୈବେଦ୍ୟରେ ଆମେ କେମିତି ଭଗବାନଙ୍କୁ ସଜେଇଛେ। ଅର୍ଥାତ୍ ହେ ଭଗବାନ, ତମକୁ ମୁଁ ସକାଳୁ ଏ ପର୍ଯ୍ୟନ୍ତ ସଜେଇ ଆସିଛି, କିନ୍ତୁ ତମେ ତମ ଚକ୍ଷୁକୁ, ତମ ଦେହକୁ, ତମ ସର୍ବାଙ୍ଗ ଦେହକୁ ଦର୍ପଣରେ ଦେଖନ୍ତୁ। ଓମ୍ ଗଂ ଗଣପତେ ନମଃ। ଦର୍ପଣं ଦର୍ଶୟାମି। ଓମ୍ ରାଙ୍ଗ ଦର୍ଶୟାମି। ଓମ୍ ଶ୍ରୀମାତା ଦର୍ଶୟାମି। ଓମ୍ ଶ୍ରୀ ରଙ୍ଗ ଦର୍ଶୟାମି। ଓମ୍ ଶ୍ରୀଚନ୍ଦ୍ର ଦର୍ଶୟାମି। ଓମ୍ ମାରୁତି ଦର୍ଶୟାମି। ଓମ୍ ତ୍ରିପୁର ସୁନ୍ଦରୀ ଦୁର୍ଗାୟ ନମଃ। ଦର୍ପଣं ଦର୍ଶୟାମି। ବାବା ମହାରୁଦ୍ର ତ୍ରିବିକ୍ରମ ନମଃ। ଦର୍ପଣं ଦର୍ଶୟାମି। ଓମ୍ ସର୍ବଦେବଦେବତାनं ଦର୍ଶୟାମି। ଓମ୍ ସର୍ବଦେବଦେବତାनं ଚାକ୍ଷୁ ପ୍ରଦେଶಂ ଦର୍ପଣं ଦର୍ଶୟାମି ନମସ୍କରୋମି। ସବୁ ଦର୍ପଣରେ ସେ ତାଙ୍କ ଚକ୍ଷୁକୁ ଦେଖିଦେଲେ। ତାପରେ ତାଙ୍କୁ ବି ବର୍ତ୍ତମାନ ଗରମ ହଉଛି, କଣ କଲେ କରି। ଓମ୍ ଗଂ ଗଣପତେ ନମଃ, ଗଣନାଥ ଗଣେଶାୟ ନମଃ। ଓମ୍ ରାମ ରାମଚନ୍ଦ୍ର ନମଃ, ଗଣେଶ ଚନ୍ଦ୍ର ନମଃ, ମାରୁତି ନମ୍ରାୟ ନମଃ। ଓମ୍ କ୍ରାୟ ନମଃ, କ୍ରାୟ ନମଃ, ତ୍ରିବିକ୍ରମାୟ ନମଃ ନମଃ। ଓମ୍ ମହାତ୍ରିପୁର ସୁନ୍ଦରୀ ଦୁର୍ଗାୟ ନମଃ ନମଃ ନମଃ। ଓମ୍ ଓମ୍ ହରେ ରାମ ହରେ ରାମ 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 ହରେ ହରେ, ହରେ କୃଷ୍ଣ ହରେ କୃଷ୍ଣ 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 ହରେ, ଶ୍ରୀ ରାମ ହରେ ରାମ ଜୟ ଜୟ ରାମ। ସଂକଟ ମୋଚନ ହରେ ରାମ ହରେ ରାମ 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 ହରେ ହରେ, ହରେ କୃଷ୍ଣ ହରେ କୃଷ୍ଣ କୃଷ୍ଣ ହରେ, ଶ୍ରୀ ରାମ ଜୟ ରାମ ଜୟ ରାମ। ସଂକଟ ମୋଚନ ହରେ ରାମ ହରେ ରାମ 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 ହରେ ହରେ, ହରେ କୃଷ୍ଣ ହରେ କୃଷ୍ଣ କୃଷ୍ଣ ହରେ, ଶ୍ରୀ ରାମ ଜୟ ରାମ ଜୟ ଜୟ ରାମ। ସଂକଟ ମୋଚନ ମାରୁତି ନନ୍ଦନ ତ୍ରିବିକ୍ରମାୟ।